तिष्ठदशाङ्गुलम् पुरुष एवेदग्ं सर्वं यद्भूतं यच्च भाव्यम् उतामृतपश्येशानो यदन्येनातिरोहति हेतावानस्य महिमा घोषायां च पुरुकपादोष विश्वभूतानि त्रिपादशामृतं दिवे त्रिपादूर्ध्व उदैत्पुरुकः पादोषे भवत्पुनः ततो वित्वं व्यक्रामत्साशनानशने अभेततो विराड जायत विराजो अधिपूरुकः सजा पश्चात् भूमिमतो पुरा तस्माद्यज्ञात् सर्वहुतः संवृतं मृगराजम् पशून् ताञ्चक्रे वायव्यानारण्य रम्या च ये तस्माद्यज्ञात् सर्व।